अथर्ववेदे द्वितीयाष्टके चतुर्थोऽध्यायः। ॐ तन्वोचामर्हसा यजन्महे पूर्वं महित्वं वृषभस्य केतवे ऐधेवयामन्मरुतस्तु विश्वणो युधेव शक्रास्तविषाणि कर्तन नित्यन्न सोनुं मधुबिभ्रत उपक्रीडन्ति क्रीडाविदथेषु हृष्वयः नक्षन्ति रुद्रा अवसानमस्मिनन्नमर्धन्ति स्वतवसोह विष्कृतम् यस्मा ऊमासो अमृता अरासतरायस्पोषम् च हविषा ददाशुषे उक्षन्त्यस्मै मरुतो हिता इव पुरूरजांसि पयसामयो भुवाः आये रजांसि तविषेभिरव्यतप्रव एवासस्वयतासो अध्रजन् भयन्ते विश्वा भुवनानि हर्म्या चित्रो योजामः प्रयताः सृष्टिषु यत्त्वेषया आमानदयन्त पर्वतान् दिवो वा पृष्ठन्नर्या अचुच्यवुः विश्वो वो अज्मन् भयते वनस्पतीरथीयन्ते एव प्रजिहीत ओषधिः यूयन्न उग्रामरुतः सुचेतुनारिष्टग्रामाः सुमतिम् बिवर्तन यत्र आवोदिद्युद्रदति कृविर्दति ऋणाति पश्वः सुधितेव बर्हणाः प्रस्कम्भदेष्णा अनवभ्रदाधसोला तृणासो विदथेषु सुष्टुताः अर्चन्त्यर्कम् मदिरस्य पीतये विदुर्वीरस्य प्रथमानि पुंस्या शतभुजिभिस्तमभिकृते रघात्पूर्भिरक्षता मरुतो यमावत जनय्यमुग्रास्तवसो विरप्शिनः पार्थनाशंसात्तनयस्य पुष्टिषु विश्वानि भद्रामरुतो रथेषु वोमिथस्पृध्येवत विषाण्याहिता हंसेष्वावः प्रपथेषु खादयोक्षो वश्चक्रा समया विवावृते भूरीणि भद्रानर्येषु बाहुषु वक्षस्सु रुक्मारभसासो अञ्जयाः हंसेष्वेताः पविषुक्षुरा अधिवयो न पक्षान्यनुश्रियोधिरे महान्तो मह्ना विभो विभूतयो दूरे दृशो ये दिव्या इव स्त्रुभिः मन्द्राः स्वजिह्वास्वरितार आसभिः सम्मिष्ट्वा इन्द्रे मरुतः परिष्टुभाः तद्वः सुजाता मरुतो महित्वनन्दीर्घम् वो दात्रमदितेरिवव्रतम् इन्द्रश्च न त्यजसा विहृणाति तज्जनायस्मै सुकृते अराध्वम् तद्वोजामित्तम् मरुतः परे युगे पुरूयच्छम् सममृता स आवत अयाधिया मनवे सृष्टिमाव्या सा कन्नरोदम् स नैराचिकित्रिरे येन दीर्घम् मरुतः शूषवामजुष्माकेन परीणसातुरासः आयत्ततनन् वृजने जनास एभिर्यज्ञेभिस्तदभीष्टिवश्याम् एष वस्तोमो मरुत इयङ्गीर्मान्दार्यस्य मान्यस्य कारोः एषायासीष्टतन्वे भयाम् विद्यामेषम् मृजनम् वीरदानुम् सहस्रन्त इन्द्रोतयो नः सहस्रमिषो हरियो गोर्ततमाः सहस्रम् रायो मादयध्यै सहस्रिण उपनोयन्तु वाजाः आनो वोभिर्मरुतो यान्त्वच्छाज्येष्ठेभिर्वा बृहद्दिवैः सुमायाः अथ यदेषान्नियुतः परमाः समुद्रस्य चिद्धनयन्दपारे निम्यक्षयेषु सुधिता धृता चीहिरण्यनिर्णिगुपरानवृष्टिः गुहाचरन्ती मनुषो न योषा सभावती विदध्येव संवाक् परा शुभ्रा अयासो यव्यासाधारण्येव मरुतो मिमिक्षुः न रोदसी अपनुदन्त घोराजुषन्त वृधम् सख्याय देवाः जोषद्यदीमसूर्याः सचध्यै विशितस्तु कारोदसी नृमणाः आसूर्येव विधतो रथङ्गात्वेष प्रतीकानभसो नेत्या आस्थापयन्त युवतिम् युवानः शुभे निमिष्टाम् विदथेषु वज्राम्
अर्को यद्वो मरुतो हविष्मान् गायद्गाथम् सुतसो मोदुवस्यन् व्रतम् विवक्न्यो य एषाम् मरुताम् महिमा सत्यो अस्ति स चायलीम् वृषमणा अहंयुस्थिरा चिज्जनीर्वहते सुभागाः पान्तिमित्रावरुणापपद्याच्चयत ईमर्यमो अप्रशस्तान् उतच्यवन्ते अच्युता ध्रुवाणि वा वृथ ईम् मरुतो दातिवारः न हीनुवो मरुतो अन्त्यस्मे आरात्ताच्चिच्छवसो अन्तमापुः ते धृष्णुना शवसाशुशुवांसोर्नो न द्वेषो धृषता परिष्ठुः वयमद्येन्द्रस्य प्रेष्ठा वयम् श्वो वोचेमहि समर्ये वयम् पुरामहि च नो अनुद्योन्तन्नरुभुक्षा नरामनुष्यात् एष वस्तोमो मरुत इयङ्गीर्मान्दार्यस्य मान्यस्य कारोः एषायासेष्टतन्वे वयाम् विद्यामेषम् वृजनम् जीरदानुम् यज्ञायज्ञावः समनातु दुर्वनिर्धियम् धियम् वो देवया उत दिग्धे आवोर्वाचः सुविताय रोदस्योर्महेव वृत्त्यामवसे सुवृत्तिभिः वव्रासो नये स्वजास्वतवस इषम् स्वरभिजायन्तधूतयः सहस्रियासो अपान्नोर्मय आसा गावो वन्द्यासो नोक्षणाः सोमासो नये सुतास्तृप्ताम् शवो हृत्सु पीतासो दुवसो नासते ऐषामंसे एषु रम्भिणी वरारभे हस्ते एषु खादिश्च कृतिश्च सन्दधे अपस्वयुक्ता दिव आवृथा यजुरमर्त्याः कषया चोदतत्मना अरेण वस्तु विजाता अजुच्यपुर्दृढानि चिन्मरुतो भ्राजदृष्टयः को वोऽन्तर्मरुतवृष्टिविद्युतोरेजतित्मनाहन्वे एव जिह्वया धन्वच्युत इशान्नयामनिपुरुप्रैषा अहन्यो ओनैदशः क्व स्विदस्य रजसो महस्परम् कावरम् मरुतो यस्मिन्नायया यच्चावयथ विथुरेव संहितम् व्यद्रिणापतथत्वेषमर्णवम् सातिर्नवोमवती स्वर्वते त्वेषा विपाकामरुतः पिपिष्वति भद्रावो रातिः पृणतो न दक्षिणा पृथुज्रयी असुर्ये एव यञ्जति प्रतिष्ठोभन्ति सिन्धवः पविभ्यो यदभ्रियाम् वाचमुदीरयन्ति अपस्मयन्त विद्युतः पृथिव्याम् यदे घृतम् मरुतः पृष्णुवन्ति असोतपृष्णिर्महतेरणाय त्वेषमयासाम् मरुतामनीकम् ते सप्सरासो जनयन्ताभ्वमादित्स्वधामि शिराम् पर्यपश्यन् एष वस्तोमो मरुत इयङ्गीर्मान्दार्यस्य मान्यस्य कारोः एषायासेष्टतन्वे वयाम् विद्यामेषम् वृजनम् जीरदानुम् महश्चित्त्वमिन्द्रयत एतान् महश्चिदसि त्यजसोऽवरूता स नो वेधो मरुताञ्चिकित्तान् सुम्नावनुष्वतमहि प्रेष्ठा अयुज्रन्त इन्द्र विश्वकृष्टेर्विदानासो निःशिधो मर्त्यत्र मरुताम् मृत्सुतिरहासमानाः स्वर्मेण्ढस्य प्रधनस्य सातौ अम्यक्सात इन्द्रवृष्टिरस्मे सनेम्यभ्वम् मरुतो जुनन्ति अग्निश्चिद्धिष्मातसेषु शुक्वानापो न द्वीपम् दधति प्रजांसि त्वन्तु न इन्द्रतम् रयिन्दा ओजिष्ठया दक्षिणयेव रातिम् स्तुतश्च यास्ते चकनन्तवाजोस्तनन्नवद्धः पीपयन्तवाजैः त्वेराय इन्द्रतोषतमाः प्रणेतारः कस्यचिदृतायोः तेषु नो मरुतो मृणयन्तु ये स्मा पुरागातूयन्ते एव देवाः प्रतिप्रयाहीन्द्रमीढुषो गृन्महः पार्थिवे सदने यतस्व अथ यदेषाम् पृथुबुध्ना स एतास्तीर्थेनार्यः पौंस्यानि तस्थुः प्रतिघोराणामेतानामयासाम् मरुताम् शृण्व आयतामुपब्धिः ये मर्त्यम् मृतनायन्तमूमैर्णावानन्न सर्गैः त्वम् मानेभ्य इन्द्र विश्वजन्यारदा मरुद्भिः शुरुधोगो अग्राः
सवानेभिस्तपसे देवदेवैर्विद्यामेषम् नृजनम् जीरदानुम् नमो नमस्ति नोऽश्वः कस्तद्वेदयदद्भुतम् अन्यस्य चित्तमभिसञ्चरेण्यमुताधीतम् विनश्यति किन्न इन्द्रजिघांससि भ्रातरो मरुतस्तव तेभिः कल्पस्व साधुयामानः समरणे वधीः किन्नो भ्रातरगस्त्य सखा सन्नतिमन्यसे विद्माहि ते यथा मनोऽस्मभ्यमिन्नदित्ससि अरम् कृण्वन्तु वेदिम् समग्निमिन्धताम् पुरः तत्रामृतस्य चेतनम् यज्ञम् ते तनवावहै त्वमीशिषे वसुपते वसूनाम् त्वम् मित्राणाम् मित्रपते धेष्ठाः इन्द्रत्वम् मरुद्भिः संवदस्वाधप्राचानऋतुथा हवींषि प्रतिव एनानमसाहमेमि सूक्तेन भिक्षे सुमतिम् दुराणाम् रराणता मरुतो वेद्याभिर्निहेणो धत्तविमुचद्भमश्वान् एष वस्तोमो मरुतो नमस्वान् हृदा दृष्टो मनसा धायि देवाः उपेमायातमनसा जुषाणा यूयम् हिष्ठा नमस इद्वृधासाः स्तुतासो नो मरुतो मृळयन्तु तस्तुतो मघवाशम्भविष्ठः ऊर्ध्वानः सन्तु कोम्यावनान्यः निविश्वा मरुतो जिगीषा अस्मादहन्त विषादीशमाण इन्द्राद्धिया मरुतो रेजमानः युष्मभ्यम् हव्यानिशितान्यासन्तान्यारे चक्रमा मृळतानः येन मानासश्चितयन्त उस्राव्युष्टिषुषवसा शश्वतीनाम् स नो मरुद्भिर्वृषभश्रवोधा उग्र उग्रेभिस्थविरः सहोदाः त्वम् पाहीन्द्रसहीयसो निर्भवा मरुद्भिरवजातहेळाः सुप्रकेतेभिः सा सहिर्दधानो विद्यामेषम् मृजनम् जीरदानुम् चित्रो वोऽस्तु यामश्चित्रभूतीषु दानवः मरुतो अहिभानवः आरे सावः सुदानवो मरुतरुञ्जतीशरुः आरे अश्मायमस्यथ तृणस्कन्दस्य नु विषः परिवृङ्क्तसुदानवः ऊर्ध्वान्नः कर्तजीवसे गायत्सामनभन्या यथा वेरच्चामतद्वावृधानम् स्वदर्वत् गावो धेनवो बर्हिष्यदब्धा आयत्सद्मानम् दिव्यम् विवासान् अर्चद्वृषा वृषभिः स्वेदुहव्यैर्मृगो नाश्नो अधियज्जुगुर्यात् प्रमन्दयुर्मनाङ्गोर्तहोता भरते मर्यो मिथुनाय जत्रः नक्षद्धोता परिसद्ममितायन्भरद्गर्भमा शरदः पृथिव्याः क्रन्ददश्वो नयमानोरुवद्गौरन्तर्दूतो न रोदसी चरद्वाक् ताकर्माशतरास्मै प्रच्यौत्नानि देवयन्तो भरन्ते द्विजोषदिन्द्रो दस्नवर्चाना सत्ये वसुज्ञो रथेष्ठाः तमुष्टुहीन्द्रयो हसत्वायः शूरो मघवायो रथेष्ठाः प्रतीतश्चिद्योधीयान् वृषण्वान्नो वृषश्चित्तमसो विहन्ता प्रयदित्थामहीनादृभ्यो अस्त्यरम् रोदसी कक्ष्ये एनास्मै संविव्य इन्द्रो वृजनन्दभूमा भर्तिः स्वधावाङ्गोपशमिवद्याम् समत्सुत्वा शूरसतामुराणम् प्रपथिन्दमम् बलितम् सयद्धैः सजोषस इन्द्रमदे क्षोणीः सूरिम् चिद्ये अनुमदन्ति वाजैः एवाहि तेषम् समना समुद्र आपो यत्त आसुमदन्ति देवीः विश्वा ते अनुजोष्या भूद्गौः सूरींश्चिद्यदिभिषावेशि जनान् वसा आमयथा सुषकाल एन स्वभिष्टयो नरान्न शंसैः असद्यथा न इन्द्रो वन्दनेष्ठास्तुरो न कर्मनयमान उक्ता विस्पर्धसो नरान्न शंसैरस्माका आसदिन्द्रो वज्रहस्तः मित्रायुवो न पूर्पतिम् सुशिष्टौ मध्यायुव उपशिक्षन्ति यज्ञैः यज्ञो हिष्मेन्द्रम् कश्चिदृह्णम् जुहुराणश्चिन्मनसा पर्यन् तीर्थेनाच्छातादृशाणमोको दीर्घो न शीघ्रमाकृणोत्यध्वा मोषोण इन्द्रात्र वृत्सु देवैरस्ति हिष्मा ते शुष्मिन्नभयाः
महश्चिद्यस्य मीढुषो यव्याह विष्मतो मरुतो वन्दते गीः एष स्तोम इन्द्र तुभ्यमस्मे एतेन गातुम् हरिवो विदो नः आनो ववृत्याः सुविताय देव विद्यामेषम् वृजनम् जीरदानुम् त्वम् राजेन्द्रये च देवा रक्षानृन् पाह्यसुरत्वमस्मान् त्वम् सत्पतिर्मघवानस्तरुत्रस्त्वम् सत्यो वसवानः सहोदाः दनो विष इन्द्रवृद्ध्रवाचः सप्त यत्पुरः शर्म शारदीर्दर्त् ऋणोरपो अनवद्यार्णायूने वृत्रम् पुरुकुत्साय रन्धेः अजावृत इन्द्रशूरपत्नीर्द्याञ्चलेभिः पुरुहूतनूनम् रक्षो अग्निमशुषन्तूर्वजानम् सिंहो नदमे अपाम् शिवस्तोः शेषन्नुत इन्द्रस्मिन् योनौ प्रशस्तये पवीरवस्य मन्धा सृजदर्णांस्य वयद्युधागास्तिष्ठद्धरे धृततामृष्टवाजान् वह कुत्समिन्द्र यस्मिन् चाकंस्यो मन्यो वज्रावातस्याश्वाः प्रसूरश्चक्रम् बृहता दभीकेभिः स्पृधो यासि षड्वज्रबाहुः जघन्वाम् इन्द्रमित्रेरोञ्चोदप्रवृद्धो हरिवो अदाशूर प्रये पश्यन्नर्यमणम् स चायोस्त्वयाशूर्ता वहमाना अपत्यम् नपत्कविरिन्द्रार्कसातोक्षाम् दासायोपबर्हणीङ्कः करत्तिस्रो मघवादानुचित्रानि दुर्योणे कुजवाचम् वृधिश्रेत् स नातात इन्द्रनम् या आगुः सहो नभो विरणाय पूर्वीः निरत्पुरो नभिदो अदेवीर्ननमोपधर देवस्य पीयोः त्वम् धुनिरिन्द्रधुनिमतीर्णोरपः सीरानः स्रवन्तीः प्रयत्समुद्रमतिशूलपर्षिपारयातुर्वशंयतुम् स्वस्ति त्वमस्माकमिन्द्र विश्वधस्यावृकतमो नरान्द्रपाता स नो विश्वासाम् स्पृधाम् सहोदा विद्यामेषम् वृजनम् जीरदानुम् मत्स्यपायिते महः पात्रस्येव हरिवो मत्सरो मदाः वृषा ते वृष्ण इन्दुर्वाजी सहस्रसातमः आनस्ते गन्तुमत्सरो वृषा मदो वरेण्यः सहावाहम् इन्द्रसानसिः पृतनाषाढमर्त्यः त्वम् हिशोरः सनिता चोदयो मनुषो रथम् सहावान्दस्युमौरतमोषः पात्रम् न शोचिषा उषाय सूर्यम् कवे चक्रमीशा न ओजसा वह शुष्णाय वधम् कुत्संवातस्याश्वैः शुष्मिन्तमोहिते मदोद्युम्निन्तम उत क्रतुः वृत्रघ्नावरिवो विदामम् श्रेष्ठा अश्वसातमः यथा पूर्वेभ्यो जरितृभ्य इन्द्रमयिवापो न दृश्यते बभूथ तामनुत्वा निविदम् जोहवेमि विद्यामेषम् वृजनम् जीरदानुम् मत्सिनोवस्य इष्टय इन्द्रमिन्दो वृषाविष प्रघायमाण इन्वसि शत्रुमन्ति न विन्दसि तस्मिन्नावेशयागिरोय एकश्चर्षणीनाम् अनुस्वधायमुप्यते यमन्नचर्कृषदृशा यस्य विश्वानि हस्तयोः पञ्चक्षितीनाम् वसो स्पाशयस्वयो अस्मद्धृग्दिव्ये वाशनिर्जहि असुन्वन्तम् समञ्जहि धूणाशंयो न ते मयाः अस्मभ्यमस्य वेदनम् दद्धि सूरिश्चिदोहते आवो यस्य द्विपर्हसोऽर्केषु सानुषगसत् आजाविन्द्रस्येन्दो प्रावो वाजेषु वाजिनम् यथा पूर्वेभ्यो जरितृभ्य इन्द्रमय इवापो न दृश्यते बभूथ तामनुत्वा निविदम् जोहवेमि विद्यामेषम् वृजनम् जीरदानुम् आचर्षणिप्रावृषभोजनानाम् राजा कृष्टीनाम् पुरुहूत इन्द्राः सुतश्रवस्यन्नवसोपमद्रिग्युक्त्वा हरे वृषणायाह्यर्वाङ् ये ते वृषणो वृषभास इन्द्रब्रह्मयुजो वृषरथासो अत्याः ताम् आतिष्ठतेभिराजाह्यर्वाङ् हवामहे त्वा सुत इन्द्रसोमे आतिष्ठरथम् वृषणम् वृषाते सुतः सोमः परिषिक्ता मधूनि युक्त्वा वृषभ्याम् वृषभक्षितीनाम् हरिभ्याम् याहि प्रवतोपमद्रिक अयम् यज्ञो देवया अयम् वियेध इमा ब्रह्माण्ययमिन्द्रसोमाः
स्वस्तीर्णम् बर्हिरातु शक्रप्रयाहि पिबा निषद्य विमुचा हरि इह ओसुष्टुत इन्द्रयाह्यर्वामुपब्रह्माणि मान्यस्य कारोः विद्यामवस्तोरवसा गृणन्तो विद्यामेषम् वृजनम् जीरदानुम् यद्धस्यात इन्द्रसृष्टिरस्ति यया बभूथ जरितृभ्य ऊती मानः कामम् महयन्तमाधग्विश्वादे अश्याम् पर्याप आयोः नघाराजेन्द्र आलभन्नो जानुस्वसारा कृणवन्तयोनो आपश्चिदस्मै सुदुका अवेशन् गमन्न इन्द्रः सख्यावयश्च जेतानृभिरिन्द्रः पृत्सुशूरश्रोताः वन्दानमानस्य कारोः प्रभर्तारथम् दाशुष उपाक उद्यन्ता गिरो यदि चत्मनाभूत् एवानृभिरिन्द्रः सुश्रवस्याप्रखादः प्रक्षो अभिमित्रिणो भूत् समर्य इषस्तवते विवाचि सत्राकरो यजमानस्य शंसाः त्वया वयम् मघवन्निन्द्रशत्रो नभिष्यामम हतो मन्यमानान् त्वम् त्राता त्वमुनो वृथे भूर्विद्यामेषम् वृजनम् जीरदानुम् पूर्वीरहम् शरदः शश्रमाणा दोषावस्तो रुषसो जरयन्तीः विनातिश्रियम् जरिमातनो नामप्योनुपत्नीर्वृषणो जगम्युः ये चिद्धिपूर्वरतसाप आसन् छाकम् देवेभिरवदन् धृतानि ते चिदवासुर्नह्यन्तमापुः समोनुपत्नीर्वृषभिर्जगम्युः न वृषाः श्रान्तम् यदवन्ति देवा विश्वा इति स्मृतो अभ्यश्नवाव जयावेदत्र शतनीथमाजीयत्सम्यम् च मिथुनावभ्यजाव न तस्य मारुधतः काम आगन्नित आजातो अमुतः कुतश्चित् लोपामुद्रावृषणन्नीरिणातिथीरमधीराजयति श्वसन्तम् इमम् नु सोममन्तितो हृत्सु पीतमुपब्रुवे यत्सीमागश्च कृमा तत्सु मृळतु पुलकामो हि मर्त्याः अगस्त्यः खनमानः खनित्रैः प्रजामपत्यम् बलमिच्छमानः उभौ वर्णावृषिरुग्रः पुपोष सत्या देवेष्वाशिषो जगाम युवोरजांसि सुयमासो अश्वारथो यद्वाम् पर्यर्णांसि दीयत हिरण्ययावाम् पवयः पृषा जन्मध्वः पिबन्ता उषसः सचेथे युवमत्यस्यावनक्षतो यद्विपत्मनो निर्यस्य प्रयज्योः स्वसा यद्वाम् विश्वपूर्तिभरातिवाजायेट्टे मधुपाभिषेच युवम् पय उश्रियायामधत्तम् पक्वमामायाममपूर्जङ्गोः अन्तर्यद्वनिनो वामृतप्सोह्वारो न शुचिर्यजते अविष्मान् युवम् हघर्मम् मधुमन्तमत्र येपो नक्षोदो वृणीतमेषे तद्वान्नरावश्विनापश्व इष्टिरथ्येव चक्रा प्रतियन्ति मध्वाः आवान्दानाय वृतीयतस्राघोरोहेण तौग्र्यो न जिव्रीः अपः क्षोणी सजते माहिनावाञ्जूर्णो वामक्षुरम् हसो यजत्रा नियद्युवेथे नियुतः सुदानो उपस्वधाभिः सृजतः पुरन्धिम् प्रेषद्वेषद्वातो न सूरिरामहे ददे सूरतो न वाजम् वयम् चिद्धिवाञ्जरितारः सत्या विपन्यामहे विपणिरहितावान् अथा चिद्धिष्माश्विनावनिन्द्यापाथो हिष्मा वृषणावन्ति देवम् युवाञ्चिद्धिष्माश्विनावनुद्योन्विरुद्रस्य प्रस्रवणस्य सातौ अगस्त्यो नरान्द्रशु प्रशस्तः काराधुनेव चितयत्सहस्रैः प्रयद्वहेथे महिनारथस्य प्रस्पन्द्रायाथो मनुषो न होता दत्तम् सूरिभ्य उत वा स्वश्विन्नासत्यारयिषा च स्याम तम् वाम् रथम् वयमद्याहुवेम स्तोमैरश्विनासु वितायनव्यम् अरिष्टनेमिम् परिद्यामि यानम् विद्यामेषम् वृजनम् जीरदानुम् कतु प्रेष्ठाः विशाम्रजीणामध्वर्यन्ता यदुन्निनीथो अपाम् अयम् वा यज्ञो अकृतप्रशस्तिम् वसुधिति अविताराजनानाम् आवामश्वासश्रुतयः पयस्पा वातरम् हसो दिव्यासो अत्याः मनोजुवो वृषणो वीतपृष्ठा एह स्वराजो अश्विना वहन्तु आवाम् रथो वनिर्न प्रवत्ताम् सुप्रबन्धुरः सुविताय गम्याः
कृष्णस्थाता रामनसोजवीयानहम् पूर्वो यजतोऽधिष्ण्यायः इहेह जाता समभावशीतामरेपसा तन्वा आनामभिस्वैः जिष्णुर्वा मन्यः सुमघस्य सूरिर्दिवो अन्यः सुभगः पुत्र ऊहे प्रवान्निचेरुः ककुहोपशाङ्कनुपिशङ्करूपः सदनानि गम्याः हरे अन्यस्य पीपयन्तवाजीर्मुक्तारजांस्यश्विनाभिघोषैः प्रवाम् शरद्वान् वृषभो न निःशाट्पूर्वीरिषश्चरतिमध्व इष्णन् एवैरन्यस्य पीपयन्तवाजैर्वेषन्तिरूर्ध्वा नद्यो नागोः असर्जिवां स्थविरावेधसागीर्बाह्ये अश्विना त्रेधाक्षरन्ति उपस्तुतामुपतन्नाथमानय्यामन्नयामन् शृणुतम् हवम् मे उतस्या वाम् वृषतो वप्ससोगे स्त्रिबर्हिषि सदसि पिन्वते नृन् वृषा वाम् मेघो वृषणा पीपायगोर्नसे के मनुषोदशस्यन् युवाम् पूषे वा अश्विना पुरन्धिरग्निमुषान्न जरते हविष्मान् उभे यद्वाम्बरिवस्या गृणानो विद्यामेषम् मृजनम् जीरदानुम् अभूदिदम् वयुनमोषु भूषतारथो वृषण्वान्वदता मनीषिणः धियम् जिन्वाधिष्ण्या विश्वदा वसु दिवो न पाता सुकृतेषु चिव्रता इन्द्रतमाहिधिष्ण्या मरुत्तमा दस्रादम् सिष्ठा रथ्या रथीतमा पूर्णम् रथम् महेथे मध्वाजितन्तेन दाश्वाम् समुपयाथो अश्विना किमत्र दस्रा कृणुथः किमासाथे जनो यः कश्चिदः विर्महीयते अतिक्रमिष्टम् जुरतम् पणेरसुम् ज्योतिर्विप्राय कृणुतम् वचस्य वे जम्भयतमभितो राजतः शुनो हतम् मृदो विदधुस्तान्यश्विना वाचम् वाचम् जरितो रत्निनीम् कृतमुभाषम् सन्नासत्यावतम् मम युवमेतम् चक्रतुः सिन्धुषु प्लवमात्मन्दन्तम् पक्षिणम् तौग्र्यायकम् येन देवत्रा मनसा निरोहथुः स्वपप्तनीपे तथोक्षोदसो महः अवविद्धम् तौग्र्यमप्सा अन्तरनारम् रणेतमसि प्रविद्धम् चतस्रो नावो जठलस्य दुष्टा उदश्विभ्यामिषिताः पारयन्ति कस्विद्वृक्षो निष्ठितो मध्ये अर्णसोऽयन्तौग्र्यो नाधितः पर्यशस्वजत् पर्णामृगस्य पतरोरिवारभ उदश्विना ऊहतु श्रोमतायकम् तद्वान्नरानासत्यावनुष्याद्यद्वाम् मानास उचथमवोचन् अस्मादद्य सदसः सोम्यादा विद्यामेषम् मृजनम् जीरदानुम् तय्युञ्जाथाम् मनसो योजवीयान् त्रिबन्धुरो वृषणायस्त्रिचक्रः येनोपयाथः सुकृतो दुरोणम् त्रिधातुनापतथो विर्नपर्णैः सुहृद्रथो वर्तते यन्न भिक्षाम् यत्तिष्ठतः क्रतुमन्तानुवृक्षे वपुर्वपुष्या सततामियङ्गीर्दिवो दुहित्रोषसा सचेथे आतिष्ठतम् सुहृतयो रथो वामनोव्रता निवर्तते हविष्मान् दिशनरासत्येष यद्ध्यैः वर्तिर्याथस्तनया यत्मने च मा वामृको मा वृकीरादधर्षीन्मा परिवर्तमुतमादिधक्तम् अयम् वाम् भागो निहित इयङ्गीर्दस्रा विमे वाम् निधयो मधूनाम् युवाङ्गोतमः पुरुमीढो अत्रर्दस्रावते वसे हविष्मान् दिशन्नदिष्टामृजो ये वयन्तामेहवन्ना सत्योपयातम् अतारिष्वरमसस्पारमस्य प्रतिभाम् स्तोमो अश्विनावधायि एहयातम् रथिभिर्देवयानैर्विद्यामेषम् मृजनम् जीरदानुम् इति द्वितीयाष्टके चतुर्थोऽध्यायः।